ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां काटङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं। त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां काटङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्।
चराचरश्वरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं
शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्व हि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं
धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्व हि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गा त्वहि भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम्। त्रैलोक्यजननीं त्व हि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम्। ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां
काटङ्कपालात्तुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्रे नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां काटङ्कपालात्तुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गात्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहम् त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरे त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां
प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वहे भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् ह्रीं शैलपुत्र्यै नमः। ॐ क्रीं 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 हुं हुं ह्रीं ह्रीं स्वाहा। हुं हुं ह्रीं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। क्रीं ह्रूं ह्रीं क्रीं क्रीं हुं हुं ह्रीं ह्रीं स्वाहा। ह्रूं ह्रीं क्रीं क्रीं हुं ह्रीं ह्रीं स्वाहा। ॐ ह्रीं ॐ ह्रीं ॐ ह्रीं शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभायां चन्द्रार्थकृतशेखरां वृषारूढां शूलधरां शैलपुत्री यशस्विनीं पूर्णेन्दुनिभां गौरीमूलाधारस्थितां प्रथमदुर्गां त्रिनेत्रां पटाम्बरपरिधानां रत्नकिरीटां नानालङ्कारभूषिता प्रफुल्लवदनां पल्लवाधरां कातङ्कपालातुङ्गकुचां कमनीयां लावण्यां स्मेरमुखिक्षीणमध्यां नितम्बिनीं प्रथमं दुर्गा त्वहि भवसागरतारिणीं धनैश्वर्यदायिनीं शैलपुत्री प्रणमाम्यहं त्रैलोक्यजननीं त्वहि परमानन्दं प्रदियां सौभाग्याम् आरोग्यदायिनीं शैलपुत्री प्रणमाभ्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाभ्यहम् ह्रीं शैलपुत्र्यै नमः।